महोदय। जय श्री कृष्ण। ओम विश्वं विष्णु षट्कारो भूत भव्य भव प्रभु भूतकृत भूत भृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोक्षर एव च योगो योग विदानेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतानिधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्वष्टास्तविष्टस्थविरो ध्रुवः अग्रः शाश्वतकृष्णो लोहिताक्ष प्रतर्दनः प्रभुस्तिक्कुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिः सर्वादिरच्युतः वृषा कबीर मे आत्मा सर्वयोग विनुत्सृतः वसुर्वसुमना सत्य सम्मात्मा संमितः समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वो निशुचि शवाः अमृत शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंशश्चतुर्भुजः भ्राजुष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः सुचिरुजितः अतीन्द्रियसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वेदविदव्यस् वेदो वेदः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनेदेश पुश्रीमान् अमे आत्मा महादिर्दृक् महेश्वासो महिर्भर्ता श्रीनिवास तथाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृतः सर्वदृक्सिंह संधाता संधिमान् स्थिरः अजो दुर्मशनशास्ता विश्रुतात्मा सुरारिः गुरु गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्राम निश्रीमान् न्यायो नेता सबे समीरनः सहस्रमुदा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निर् अनिनोधरधीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधु जन्यो नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शिष्टकृशुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषा हि वृषभो विष्णु वृषपर्वो विशोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रुपश्यपि विष्टप्रकाशनः ओजस्तेजोदुतिधर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करदुतिः अमृतः शाश्वत अमृतांशुद्भवो भानुशशबिन्दुः सुरेश्वरः अंशदं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सह सृजनन्तजित् इष्टो विशिष्टे शिष्टेश्च शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपाननिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारनस्तार शूरः शौरिजनेश्वरः अनुकूलशतावर्त पद्मी पद्मिनीभेक्षणः पद्मदाभो रवीन्द्राक्ष पद्मगर्भशरीरभूत महदिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः
विक्षरो रोहितो मार्गो हेतु दामोदर सह महीधरो महाभागो वेगवान् मिताशनः उद्भव शोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गणो गुरुवा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परिधिरः परस्पष्ट स्पृष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणद प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुधोक्षजः ऋतुः सुदर्शनकाल परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावनस्थानु प्रमाणं बीजमव्ययम् अर्थो नर्तो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री शमः श्यामः समीहनः यज्ञ इज्जो महज्जश्च कर्तुः सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः सुघोषः सकदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वप्नो स्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकुद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिस्नेमि सत्त्वस्त सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपस्सोम पुरजित् पुरुषत्तमः विनय जय सत्यसंधो दाशार्हा सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधननन्तात्मा महोदधिशोऽन्तकः अजो महार्य स्वाभाव्यो जिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः महेशि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदिस्थिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविंद सुषेण कनकांगदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वांगजित कृष्णो दृढः संकर्षणोच्युतः वरुणो वारुणो वृष्य पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगतिसत्तमः सुधन्वाखण्ड परशु दारुणोत्रविनप्रदः दिविस्पृक् सर्वदृक्व्यासो वाचस्पतिरो निजः त्रिसामा सामगस्साम निर्वाणं भेषजं विशप संन्यासकृशमशान्तो निष्ठा शान्तिपरायणं शुभांग शांति दशष्टा कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता श्रीमकुशिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेय श्रीमाल्लोकत्रयश्रेयः स्वक्षस्वङ्गशतानन्दो नन्दे ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकेतिश्चिन्न संशयः उद्दीर्ण सर्वचक्षुषुननिश शाश्वतस्थिरः भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानचितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत प्रद्युम्नो मितविक्रमः कालनेमिनिहावीर शूरिशौरिजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामी कांतकृतागमः अनिर्देश पुरुविष्णु वीरो नंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तो महायज्वा महायज्ञो महावीः सत्त्वप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरयिता पुण्यकीर्तिर्नामन्यः नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरवसुमना हविः सद्गतिः सत्यकृतिः सत्ता सद्भूतिः सत्यपरायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पतो दृप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनैकसवक्क किं यत्त पद्मननुत्तमं लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरान्दश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीलश्चलश्चलः अमानिमानदोमान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजो धन्य सत्यमेधाधराधरः तेजो वृषोदुतिधर सर्वशस्त्रभृतां वरः
प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्बाहुश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंग सुतंतस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः अर्को वाजशन शृंगी जयंत सर्वविजयी सुवर्णबिंदु रक्षोभ्य सर्व वागीश्वरेश्वरः महारुद्रो महाभर्ता महारुद्रो महागर्ता महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जनः पावनो नीलः अमृतांशोऽमृतपुः सर्वज्ञ सर्वतोमुखः सुलभः सुवृतश्चिद्रश्चतुर्जिच्छत्रुतापनः नाग्रोदुम्बरश्वत्तश्चानुरान्द्रनिषूदनः सहस्राचिः सप्तजिह्वः सप्तेगाः सप्तवाहनः अमूर्तनदोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कुशस्थूल गुणमुन्निर्गुणो महान् अद्रुतस्वद्रुतस्वास्य प्राङ्वांशुवंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामुदः आश्रमशमश्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होरः प्रियकृत्प्रीतिवर्धनः व्यासंगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविविरोचनः सूर्य सविता रविलोचनः अनन्तहुतभृद्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विन्नस्तदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलकपिरप्ययः स्वस्तिदः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्रकुण्डली चक्री विक्रम युजित शासनः शब्दादिगशब्दशः शशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः शमिनां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनप्यर्यवस्ततः अनन्तरूपोऽनन्तशैर्जतमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिरागदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वः सत्पथाचार प्राणद प्रणवः पनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं विदेकात्मा जन्म मृत्युजरादिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभृक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनषष्ठाशीतिशः पापनाशनः शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति। जय श्री कृष्ण।